नमस्कारः। अद्य ज्योतिषगणितस्य स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्यतनीयः यः खलु पत्रं वर्तते तद्वर्तते षोडशः पत्रम्। एवञ्च यः खलु पाठः वर्तते स वर्तते सप्तदशः पाठः। वासुदेवशास्त्री नीलाम्बरश्च। वस्तुतः पाठस्यास्य अध्ययनेन वा ज्योतिषशास्त्रस्य इतिहासे रुचिः भविष्यति। ज्योतिषशास्त्रे वा भारतीय ज्योतिषशास्त्रस्य इतिहासे ये आचार्याः आसन् तेषां प्रतिपादनम् अत्र इतिहासस्य विषये भविष्यति। अनेनैव प्रकारेण पाठस्यास्य कानिचित् उद्देश्यानि सन्ति येषां ज्ञानेन पाठे रुचिः भविष्यति। अतः यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते ज्योतिषशास्त्रस्य लेखकानां विषये ज्ञानं भविष्यति। अर्थात् यः खलु पाठः पठिष्यति स तु ज्योतिषशास्त्रस्य आचार्याणां विषये वा तेषां विषये ज्ञानं प्राप्स्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते वासुदेवस्य नीलाम्बरस्य च ज्योतिषीययोगदानं विज्ञाय पाठकानां मनसि ज्योतिषशास्त्रस्य अध्ययनाय जिज्ञासा भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते वासुदेवस्य नीलाम्बरस्य च परिचयस्य उपस्थापने दक्षता आगमिष्यति। उभयोः लेखकयोः ज्योतिषशास्त्रे वास्तविकयोगदानस्य ज्ञानं भविष्यति। यथा वयं जानीमः यत् वेदस्य षडङ्गानां मध्ये ज्योतिषं नेत्ररूपम् अङ्गं विद्यते। यथा भास्कराचार्येण कथितं वर्तते सिद्धान्तशिरोमणौ शब्दशास्त्रं मुखं ज्योतिषं चक्षुषी श्रोत्रमुक्तं निरुक्तं च कल्पः करौ या तु शिक्षा तु वेदस्य सा नासिका पादपद्मद्वयं छन्द आद्यैर्बुधैः। अर्थात् शब्दशास्त्रम् इत्युक्ते व्याकरणं मुखं वर्तते, ज्योतिषशास्त्रं चक्षुषी नेत्ररूपं वर्तते, श्रोत्रं तु निरुक्तं कथितं वर्तते, एवञ्च कल्पः तु कल्पनामकं वेदांगं, करौ इत्युक्ते हस्तौ च या शिक्षा वर्तते तत्तु शिक्षानामकं वेदांगं वर्तते, सा नासिका अस्ति। पादपद्मद्वयम् अर्थात् द्विपादौ छन्दः छन्दनामकं वेदांगं वर्तते। आद्यैः प्राचीनैः बुधैः विद्वद्भिः ज्योतिषशास्त्रमनीषिभिः एवं कथितम्। अनेन ज्ञायते यत् ज्योतिषशास्त्रं वेदस्य नेत्रं वर्तते। नेत्रस्य कार्यमस्ति अवलोकनं। नेत्रं विना जनाः लोके किमपि न द्रष्टुं समर्थाः भविष्यन्ति। नेत्रविहीनस्य जीवनम् अन्धकारमयं भवति। नेत्रहीनस्य लोके कीदृशी उपेक्षा भवति तत्र भवन्तः जानन्ति एव। अतः यदि जीवनं स्यात् तर्हि नेत्रे आवश्यके भवतः। यथा पुरुषः नेत्रहीनत्वात् लोके अशुभः भवति, जनाः तं नेत्रहीनं पुरुषम् अशुभं मन्यन्ते। यात्रादिकाले काणः नेत्रहीनो वा यदि सम्मुखे आगच्छति तदा ते अशुभं विज्ञाय यात्रां न कुर्वन्ति, अथवा आवश्यके सति किञ्चित् कालपर्यन्तं यात्राम् अवरुद्ध्य भगवतः स्मरणं कृत्वा पुनः गच्छन्ति। तथैव नेत्रस्वरूपभूतं ज्योतिषशास्त्रं विना अपि लोकव्यवहारः अन्धमयः स्यात्। ज्योतिषशास्त्रस्य वा ज्योतिषशास्त्रेण मुहूर्तज्ञानं विना कस्मिंश्चित् कार्ये प्रवृत्तः चेत् अशुभं भवति, कार्यस्य सिद्धिर्न भवति। जीवने किं करणीयं, भाग्यः कीदृशः वर्तते, कस्मिन् कार्ये सफलता भविष्यति, जीवने कदा किं भविष्यति, एतत् सर्वं ज्योतिषशास्त्रमाध्यमेन वयं जानीमः। कालेन लोकस्य सञ्चलनाय ज्योतिषस्य महती भूमिका वर्तते। तत्र कालविधानशास्त्रत्वात् ज्योतिषशास्त्रं कल्प, युग, वर्ष, मास, ऋतु, पक्ष, तिथि, दिवसादीनां नियन्त्रणं करोति, अर्थात् येषां सम्बन्धे विचारयति। तदनन्तरं ज्योतिषशास्त्रीयगणनानुरोधेन एव समयेन सूर्योदयः, सूर्यास्तः, सूर्यादिग्रहणं, तिथिनक्षत्रादीनां निर्धारणं भवति। ज्योतिषमाध्यमेन
व अनेनैव माध्यमेन एव भूत भविष्यत् वर्तमान कालस्य ज्ञानं क्रियते। अतः ज्योतिषशास्त्रं विना जीवन पद्धति तस्माच्छादिता भविष्यति। बिना ज्योतिषशास्त्रेण जीवनं दुष्करं भविष्यति। सर्वप्रथमं तत्र यज्ञाधिकरणार्थं मुहूर्तज्ञानाय ज्योतिषशास्त्रस्य प्रयोगः सञ्जातः। ततः शनैः शनैः ज्योतिषशास्त्रस्य विकासः जातः। सम्प्रति जनाः ज्योतिषशास्त्रनिर्दिष्टमार्गानुयायिनः अभवन्। पदे पदे ज्योतिषस्य आवश्यकता जनाः अनुभूयन्ते। विकासक्रमे अपि ज्योतिषशास्त्रस्य विकासः सहायकः। ज्योतिषज्ञाः स्वकीयं योगदानं यच्छन्ति। तेषु मध्ये एव बापुदेवशास्त्री नीलाम्बरश्च ज्योतिषशास्त्रस्य पोषणं कृतवन्तौ। ययोः विषये यत्र वयम् अध्ययनं करिष्यामः। प्रथमं तावत् बापुदेवशास्त्री महोदय सम्बन्धे यदा विचार्यते तदा तस्य परिचयप्रसङ्गे इत्थमपि वक्तुं शक्यते यत् बापुदेवशास्त्री महोदयः ज्योतिषशास्त्राम्बरे नृसिंहनाम्ना अपि प्रसिद्धिः। बापुदेवशास्त्री महोदयस्य जन्म 43+710 शाके तत्र 670+1800 संवत्सरे कार्तिक शुक्लपक्षे षष्ठ्यां तिथौ रविवासरे तदनुसारेण अक्टूबर मासस्य 24 दिनाङ्के तत्र 49+1800 ख्रीष्टाब्दे अभवत्। तत्र महाराष्ट्रप्रान्तान्तर्गते अहमदपुरे नगरे गोदावर्यां तटे टोङ्के इति नाम्नि ग्रामे ऋग्वेदाध्यायी तत्र चितयावन ब्राह्मणस्य गृहे अभवत्। बापुदेवस्य पितुः नाम पंडित श्री सीतारामशास्त्री, पितामहस्य नाम सदाशिवः, पितामहः चिन्तामणिपराञ्जये आसीत्, जनन्याः नाम श्रीमती सत्यभामा च आसीत्। महामहोपाध्यायस्य पंडित बापुदेवशास्त्री महोदयस्य नामकरणं नृसिंह इति पित्रा कृतम्। जनैः अत्यंत प्रियत्वाद् अस्य बालकस्य नाम बापू अपि अभवत्। बापू नाम्ना एव एष प्रसिद्धो जातः। चेत् बापुदेवशास्त्री महोदयस्य वंशपरम्परायाः अध्ययनं चेत् क्रियते तदा चिन्तामणिपराञ्जये प्रपितामहः, श्री सदाशिवः पितामहः, श्री सीतारामशास्त्री पिता, श्रीमती सत्यभामा माता, अनेनैव प्रकारेण बापुदेवशास्त्री। पंडित बापुदेवशास्त्री स्वकालस्य महान् विद्वान् प्रतिभासम्पन्नः ज्योतिषज्ञः आसीत्। तस्मिन् काले आङ्ग्लभाषायाः शिक्षया सह पाश्चात्यगणितस्यापि स्वदेशे प्रचारः अभवत्। किन्तु भारतीयसिद्धान्तज्ञानां ध्यानं शास्त्रीयं विषयं प्रति नाकृष्टो अभवत्। बापुदेवशास्त्री महोदयः स्वकीयया प्रतिभया भारतीयज्योतिषाय एकम् उत्कृष्टं स्थानं प्रदत्तवान्। एषा वा बापुदेवस्य महती उपलब्धिः। बापुदेवस्य प्रारम्भिकी शिक्षा नागपुरे एकस्मिन् मराठी विद्यालये अभवत्। तत्र अङ्कगणितस्य बीजगणितस्य च शिक्षाम् अर्जितवान्। तत्र धुन्दिराजमिश्राद् बीजगणितं लीलावती ग्रन्थं च अधीतवान्। बापुदेवस्य प्रतिभया प्रभावितः ब्रिटिश राजनैतिको नरः वैन्सलाट् विल्किन्सन् महोदयः सिंहोरथ संस्कृत महाविद्यालये तस्य नामाङ्कनं कारितवान्। यत्र सिद्धान्तशिरोमणि ग्रन्थं तत्र यूक्लिडीय ज्यामितिः यूरोपीय विज्ञानस्य च शिक्षां प्राप्तवान्। पंडित सेवारामः तत्र विल्किन्सन्स् च बापुदेवस्य शिक्षकौ। 15 फरवरी 24+1800 ईस्वीये बापुदेवशास्त्री महोदयस्य नियुक्तिः वाराणस्यां राजकीय महाविद्यालये ज्योतिषशिक्षकपदे सञ्जाता। तत्र शास्त्री महोदयः रेखागणितं पाठयन् आसीत्। बापुदेवशास्त्री महोदयः प्रथमः ब्राह्मणः आसीत् यो भारतीय खगोलस्य पाश्चात्य खगोलस्य च उभयोः प्राध्यापकः आसीत्। असौ हि महापुरुषः प्रयागस्थ विश्वविद्यालयस्य च परिषदः सदस्यः तथा च आयर्लैंड
ग्रेट ब्रिटेन देशयोः रॉयल सोसाइटी नाम्न्याः समितेः सम्मानितः सदस्यः आसीत्। तत्र 12अधिक-1800 शाके दिवंगतः संजातः। चेत् बापूदेव महोदयस्य उपाधिः प्रसंगे यदा विचार्यते तदा बापूदेव शास्त्री महोदयः महामहोपाध्याय इति पदवीं लब्धवान्। 87-1800 ईस्वीये महाराज्ञी विक्टोरिया महोदयायाः स्वर्णजयन्ती समारोहस्य आयोजने संस्कृतपण्डितानां कृते सम्मानाय सर्वप्रथमे एव महामहोपाध्याय नाम्ना उपाधेः निर्माणे संजाते सति आदौ बापूदेवशास्त्री महोदयः महामहोपाध्याय इति उपाधिना समलङ्कृतः। तत्र बापूदेव महोदयस्य ज्योतिषविषयस्य शिष्यपरम्परायां चन्द्रदेव पाण्ड्या, पंडित विनायक शास्त्री वेतालजी इत्यनयोः नाम समागच्छति। यौ बापूदेव शास्त्री महोदयस्य परम्परायाः निर्वहनं कृतवन्तौ। पश्यन्तु तावत् आलेखेऽस्मिन् तत्र यः खलु प्रथमः वर्तते तद् वर्तते स वर्तते चन्द्रदेव पाण्ड्या, अनेनैव प्रकारेण पंडित विनायक शास्त्री वेतालजी। वस्तुतः बापूदेव शास्त्री महोदयस्तु गणितशास्त्रस्य नवीनान् ग्रन्थान् निर्माय सम्पाद्य च शिष्याणां महोपकारं कृतवान्। शास्त्री महोदयः बीजगणितं नामकं ग्रन्थं हिंदी भाषायां विलिख्य 59-1800 ईस्वीये मुंबई नगरतः प्रकाशीकृतवान्। इंग्लिश जर्नल ऑफ लेख मध्ये तत्र इंग्लिश जर्नल ऑफ एजुकेशन शोधपत्रिकायां सिद्धांत ज्योतिष विषयम् अवलंब्य लिखिते एकस्मिन् लेख मध्ये बापूदेव शास्त्री महोदयेन बहवः त्रुटयः उद्घाटिताः। लेखकस्तु ताः त्रुटिः स्वीकृतवान्। बापूदेव शास्त्री महोदयः भास्कराचार्यस्य सिद्धांत शिरोमणेः अनुवादं कृतवान्। अस्य प्रकाशनं काश्यां 61-1800 ईस्वीये अभवत्। विल्किन्सन महोदयेन सह सूर्यसिद्धान्त एन एन्शियंट सिस्टम ऑफ एस्ट्रोनॉमी नामकस्य ग्रन्थस्य रचनां कृतवान्, यत्र सूर्यसिद्धान्तस्य आङ्ग्लभाषायाम् अनुवादः वर्तते। अयं ग्रन्थः एशियाटिक सोसाइटी ऑफ बंगाल इत्यनया संस्थया प्रसिद्धग्रन्थमालायां तत्र विल्लोथिका इंडिकायां प्रकाशितं कारितवान्। अस्य दृक्सिद्धपञ्चाङ्गं वाराणसी संस्कृत विश्वविद्यालय वाराणसीतः अद्यापि प्रकाशितो भवति। बापूदेव शास्त्री महोदयः अन्यान् यथा रेखागणितं प्रथमाध्यायः, सरलत्रिकोणमितिः, प्राचीन ज्योतिषाचार्य वंशवर्णनं, सायनवादः स्वोत्तरः, तत्त्वविवेकपरीक्षा, मानमन्दिरस्थ यंत्रवर्णनम्, 18 विचित्र प्रश्न संग्रहः, फलितविचारः, अंकगणितं, बीजगणितञ्च एतान् ग्रन्थान् विरचितवान्। चेत् क्रमेण यदा विचार्यते यथा सूर्यसिद्धान्तः सोपपत्तिकः, फलितविचारः, सायनवादः, मानमन्दिरवर्णनं, प्राचीन ज्योतिषाचार्य वंशवर्णनं, तत्त्वविवेकपरीक्षा, विचित्र प्रश्न संग्रहः, सोत्तरः, तत्र अतुलयन्त्रं, पंचकोशीय यात्रा निर्णयः, नूतन पंचांग निर्माणम् एवंच पंचांगोपपादनम्, ततः चलरेखागणितं। तस्य हिंदी भाषायां विरचिताः ग्रन्थाः अपि सन्ति, यथा बीजगणितं, व्यक्तगणितं, भूगोलवर्णनं, खगोलसारः। एषु ग्रन्थेषु सरलत्रिकोणमितिः प्रसिद्धः ग्रन्थोऽस्ति। एतद्विषये नीलाम्बराचार्यः कथयति यद् गोलपाण्डित्यविशेषरङ्गे सिद्धान्तकर्तुः पटुताविभङ्गः शम्भूषयन् शङ्करराजधानीं विद्याप्रदाता जगतामिदानीम्। अर्थात यद् गोलस्य रेखागणितस्य पाण्डित्य विशेषरंगे अर्थात पाण्डित्यस्य ज्ञानस्य विशेषे विशिष्टे रंगे अर्थात आश्रये मंचे वा सिद्धान्तकर्तुः अर्थात ज्योतिषशास्त्रस्य सिद्धान्तस्कन्धस्य रचनाकारस्य पटुता दक्षतायाः, विभङ्गः अर्थात अवरोधः सोपानः, शम्भूषयन् अलङ्कुर्वन्,
शंकर राजधानीम अर्थात शंकरस्य शिवस्य राजधानीम शासन देशम अर्थात काशीम विद्या प्रदाता अर्थात ज्ञानदाता शिक्षकः जगताम अर्थात संसारे इदानीं संप्रति वर्तमान काले चेद अस्य सरलार्थः क्रियते तदा कविः कथयति यत् वर्तमान काले शंकर राजधानीं काशीम अलंकुर्वन् संसारेऽस्मिन् एकमात्रः ज्ञानदाता शिक्षकः बापुदेव शास्त्री एव वर्तते। यः ज्योतिषशास्त्रस्य सिद्धांत स्कंदस्य कर्ता रेखागणिते च दक्षः तेन सह पांडित्य वैदुष्ये शिखरे संस्थितो वर्तते। नीलांबरस्य परिचयः अत्र मया प्रसंगेन समुपस्थाप्यते। नीलांबरः एकः मैथिलीयः ब्राह्मणः आसीत्। नीलांबरः पटनानगरे निवसन् स्वीयां शिक्षाम् अर्जितवान्। ज्योतिषशास्त्रस्य अध्ययनं परंपरया कृतवान्। नीलांबरः जीवनाथस्य अनुजः आसीत्। तस्मात् ज्ञायते यत् जीवनाथस्य पिता एव नीलांबरस्य अपि पिता आसीत्। अतः नीलांबरस्य पितुः नाम शंभुनाथः इति। असौ बहुशाम् आदृतो ज्योतिषिकः। नीलांबरस्य जन्म 45 शताब्दे अभवत्। 5+18 शताब्दे पंचत्वम् आप्तवान्। तत्र नीलांबरः यूरोपीय पद्धत्या गोलप्रकाशाख्यं चतुष्पाद ग्रंथं प्रणीतवान् आसीत्। अस्मिन् ग्रन्थे 5 अध्यायाः सन्ति। अस्मिन् विषये उक्तं यत् तत्र गंगा गंडकी संगमे हरिहर क्षेत्रं चितौ विस्तृतं तस्मात् क्रोश युगान्तरे सुरनदी तीरे परे दक्षिणे ख्याते पाटलिपुत्र संज्ञनगरे विद्वज्जनैर्मण्डिते ज्योतिर्दर्शन सर्वदर्शनसया मान्यो वदान्यो विदाम्। श्री शंभुनाथः सुकृतैकगाथा तत्र कृपैकपाथः पतिरीनाथः अभूद्विजेन्द्रः तत्र सुचकोरचन्द्रः छिता उपेन्द्र स्मरणे वितन्द्रः तदंगजः सर्वविदा समानः त्रिस्कन्धपारंगमताभिधानः चकास्ति शिष्यादिविराजमानः श्रीजीवनाथः कविलब्धमानः। तदनन्तरं कविः कथयति नीलांबराख्यो तत्र नीलांबराख्यो कृततत्कनिष्ठस्तल्लब्धबोधः परमैकनिष्ठः गोलप्रकाशाभिधमाशुबोधं निरस्त संदेह मनोनुरोधम। अस्य श्लोकस्य शब्दार्थः यदा क्रियते तदा गंगा गंडकी संगमे अर्थात गंगा भागीरथी गंडकी नेपाल सन्निकटे गंडकी नदी वर्तते। गंगा गंडकयोः संगम स्थले यत्र गंगा गंडक्या मिलति हरिहर क्षेत्रम अर्थात हरिविष्णोः हरः शिवस्य च क्षेत्रम स्थानं यत्र विस्तृतं प्रसिद्धं वर्तते। तस्मात् गंगा गंडकी संगम स्थानात् क्रोशयुगान्तरे अर्थात क्रोशः स्थानस्य दूरस्य मापनम् अस्ति। युगः 2 अंतरे अर्थात आभ्यन्तरे अर्थात द्विक्रोशात् पूर्वे एव शूरनदीतीरे गंगायाः तटे परे भागे दक्षिणे दक्षिण दिग्भागे ख्याते अर्थात प्रसिद्धे पाटलिपुत्र संगीकनगरे अर्थात पाटलिपुत्र नाम नगरे पटना नगरे वर्तमाने बिहार प्रदेशे वर्तते। विद्वज्जनैर्मण्डिते अर्थात विद्वद्भिः जनैः समावृत्ते। ज्योतिर्दर्शन सर्वदर्शनसयाः अर्थात सर्वदर्शनयसः अर्थात ज्योतिषशास्त्रेण दर्शनशास्त्रेण अन्यान्य षड्दर्शनैश्च यशसा प्रतिष्ठितः मान्यः अर्थात सर्वजनैः सम्मानितः। वदान्यो अर्थात अस्पष्ट वक्ता। व्युत्पन्नमतिर्वा विदाम विदुषां श्रेष्ठः। श्री शंभुनाथ अर्थात श्री शंभुनाथ एक विद्वान आसीत् यस्य सुकृतैक गाथा अर्थात सुकृतिनां पुण्यानां तेन कृत सुकार्याणाम् एव मात्रैक गाथा जनाः गायन्ति स्म। तत्र कृपैकपाथः अर्थात कृपया एव यस्य मार्गः अर्थात यह निरंतरं सर्वैः जनैः सह कृपया व्यवहारः करोति स्म। तदनन्तरं पतिरीशनाथ अर्थात यस्य पतिः स्वामी
ईशनाथ अर्थात भगवान साक्षात सदाशिव आसीत्। अभूत द्विजेषु अर्थात एतादृशः द्विजेषु श्रेष्ठः शंभुनाथ। सुचकोरः चंद्र अर्थात यथा चकोर पक्षिणः चंद्रमेव इच्छन्ति तथैव द्विजगणाः चंद्रस्वरूपं शंभुनाथं वांछन्ति। छिता उपेन्द्र अर्थात छितौ पृथिव्याम, उपेन्द्र अर्थात विष्णु इव शासकः यस्य सदृशः, स्मरणे अर्थात स्मरण करणे, सती वितंद्र अर्थात तंद्रा रहित विगतः तंद्रा यस्मात्, यस्य स्मरणेन पापाद मुक्तिर्भवति तदंगजः अर्थात तदात्मजः। अर्थात श्री जीवनाथ नामकः पुत्रः कविलब्धमानः अर्थात कवि भी विद्वद् भी लब्ध प्राप्त मानम इत्युक्ते सम्मानम येन सह तस्य कनिष्ठः अनुजः नीलांबराख्यो कृत अर्थात नीलांबर नामकः तस्य पुत्रः। अर्थात शंभुनाथस्य पुत्रः नीलांबरः नामकः वृतः रचनां कृतवान्। तत्कनिष्ठः तल्लब्धबोधः अर्थात जीवनाथस्य कनिष्ठः लघु तेन जीवनाथेन बोधः ज्ञानं प्राप्य जीवनाथेन ज्योतिष ज्ञानं प्राप्तवान्। परमैकनिष्ठः अर्थात परम एकाग्रचित्तः गोलप्रकाशाभिधमासु बोधम अर्थात गोलप्रकाश नामकं शीघ्रं बोध्यम अर्थात शीघ्र बोधकारकम ग्रंथम अर्थात निरस्त संदेहम मनोनुरोधम अर्थात समस्त संदेहम शंकाम निस्तरकरणार्थम मनः अर्थात मनसा अनुरोधेन एतादृशं ग्रंथं कृतवान्। चेद अस्य सरलार्थः क्रियते अर्थात यस्मिन् स्थले गंगा गंडक्योः संगमः भवति तदस्थलं हरिहर क्षेत्र नाम्ना प्रसिद्धः वर्तते। गंगा गंडक्योः संगम स्थानतः द्विक्रोशान्तरे पूर्वे एव गंगायाः अपरस्मिन् तटे दक्षिणे दिक्भागे पाटलिपुत्र नाम्नि प्रसिद्धे नगरे विद्वद्भिर्जनैः समावृत्ते अर्थात् शास्त्रेण सर्वदर्शन शास्त्रेण षड्दर्शनैश्च ज्ञानेन यशसा प्रतिष्ठितः जनैः सम्मान्यः स्पष्टवक्ता व्युत्पन्नमतिः विदुषां श्रेष्ठ एकः श्री शंभुनाथ नामकः विद्वान् आसीत्। यस्य कृतः शुकार्याभिः प्रभाविताः तत्रस्थाः जनाः तस्य एव अर्थात शंभुनाथस्य एव गाथा गायन्ति स्म। दया एव यस्य मार्गः आसीत् अर्थात यह जनैः सह कृपापूर्ण व्यवहारः सदैव करोति स्म। यस्य स्वामी इष्टदेवः भगवान् सदाशिवः आसीत्। अनेनैव प्रकारेण एतादृशः द्विजेषु श्रेष्ठः चकोराणां कृते चन्द्रमेव पृथिव्यां विष्णुसदृशः यथा विष्णोः स्मरणे पापानां दुःखानां च विनाशः भवति तथैव यस्य स्मरणेन शंभुनाथस्य स्मरणेन शङ्कानां समाधानं तथैव शंभुनाथः आसीत्। तस्य पुत्रः शममतिः ज्ञानसम्पन्नः श्रीजीवनाथ नामकः एकः ज्योतिषज्ञः आसीत् यः विद्वद्भिः सम्मानितः आसीत्। तस्य श्रीजीवनाथस्य अनुजः नीलांबरः नामकः एकः कविः आसीत्। तस्य एव अयं ग्रन्थः वर्तते। यह नीलांबरः परम एकाग्रचित्तः स्थिरमतिः गोलप्रकाशं नामकं शीघ्रबोधकारकं समस्त शंकां निरस्तकरणार्थं मनसानुरोधेन स्वीयेन चित्तेन एतादृशं ग्रन्थं कृतवान्। चेत् नीलांबर महोदयस्य रचना प्रसंगे यदा विचार्यते तदा नीलांबरस्य एकस्याः एव रचनायाः प्रमाणं मिलति। यस्य श्लोकः उक्तश्लोके कृतो वर्तते। गोलप्रकाशः एव नीलांबरस्य मौलिकी रचना वर्तते। अनेनैव प्रकारेण तत्र न कोऽपि विशेषः वर्तते नीलांबर महोदयस्य जीवन प्रसंगे। तदनन्तरं यथा वयं जानीमः यत् का वर्तते पाठस्यास्य चेत् पाठस्यास्य सारांशत्वेन अध्ययनस्य यदि इच्छा वर्तते तर्हि केन प्रकारेण अस्य अध्ययनं कर्तुं शक्यते। यथा वयं जानीमः यत् नृसिंहापराभिधेयस्य बापुदेवस्य बहुषु ग्रन्थेषु त्रिकोणमितिः प्रसिद्धो ग्रन्थः वर्तते। विपश्चित् असौ 43+17तमे शकाब्दे जातः आसीत्। तत्र 22+18 शकाब्दे
पंचत्वं माप्तश्च। अस्य हि अन्ये लघुकाया बृहत्कायाश्च द्वादशाधिकाः ग्रन्थाः सन्ति। अनेनैव प्रकारेण नीलाम्बरः यदा वर्तते तदा 45+17तमे मितशकाब्दे जातेन नीलाम्बरे प्रकाशाख्यो ग्रन्थः प्रणीतवान्। तत्र 5 अध्यायाः सन्ति तस्मिन् ग्रन्थे, अर्थात् ज्योतिपत्तिः, त्रिकोणमिति, चापीयरेखागणित, चापीयत्रिकोणमिति प्रश्नविषयाख्याः। वस्तुतः एका तत्र वर्तते पदं यत्र महामहोपाध्यायः, अर्थात् महामहोपाध्याय इति एका पदवी उपाधिर्वा वर्तते, या बापूदेवस्य समये एव 87-अधिक-18तमे ईस्वीये विक्टोरिया महोदयायाः स्वर्णजयन्ती समारोहे सर्वप्रथमं संस्कृतपण्डितानां कृते सम्मानाय स्वीकृतः आसीत्, यत्र सर्वप्रथमं महामहोपाध्याय इति पदवीं बापूदेव शास्त्री महोदयः एव लब्धवान्। तत्र चेद् बापूदेवस्य प्रसङ्गे यदा विचार्यते, बापूदेवेन प्रतिपादितं वा प्रतिपादितेषु ग्रन्थेषु सरलत्रिकोणमितिः वर्तते, यस्य चर्चा ज्योतिषजगति प्रमुखत्वेन मणिसदृशो भवति वा मणित्वेन तिष्ठति। केन प्रकारेण यत् गणितं विना गोलस्य ज्ञानं नैव भवितुमर्हति। भास्करेणापि प्रतिपादितं यत्र गोलस्य कीदृशं महत्त्वं वर्तते भारतीयज्योतिषशास्त्रे सिद्धान्तस्कन्धे वा। एतेषां विषयाणां चेत् ज्ञानमेव न वर्तते वा गणितस्यैव ज्ञानं न वर्तते, तर्हि गोलस्य ज्ञानं कदाचित् नैव भवितुमर्हति। अतः प्रथमं तावत् गोलस्य ज्ञानं कर्तव्यं, तदनन्तरं ज्योतिषशास्त्रस्य अध्ययनं कर्तव्यम्। अतः इति सिद्धान्तम् अवलम्ब्य तत्र बापूदेवशास्त्री महोदयेन प्रथमं गणितसम्बन्धिनः ग्रन्थाः रचिताः। तेनानुरोधेन अर्थात् गणितशास्त्रानुरोधेन एव गोलशास्त्रे वा सिद्धान्तस्कन्धे गतिः भविष्यति। वस्तुतः सिद्धान्तस्यैव लक्षणम् इदं वर्तते यत् प्रलयान्तकालकलना मानप्रभेदः क्रमान् चारश्च द्विशदां दध्याच गणितं प्रश्नस्तथा सोत्तरः भूधिष्ण्यग्रह संस्थितेश्च कथनं यन्त्रादि यत्रोच्यते सिद्धान्तः स उदाहृतोऽत्र गणितस्कन्ध प्रबन्धे बुधै। अर्थात् यत्र विविध प्रश्नानां गणितादिकानां चापीय त्रिकोणमिति संबंधी प्रश्नानां यत्र सोत्तराः प्रश्नाः सन्ति तस्यैव संज्ञा सिद्धान्तशास्त्रः क्रियते। यत्र त्रुट्याद्यारभ्य एवञ्च कल्पपर्यन्त कालस्य गणना वर्तते तदेव वर्तते सिद्धान्तस्कन्धः। अनेनैव प्रकारेण यत्र गोलस्य वर्णनं सम्यक्तया वर्तते स वर्तते सिद्धान्तस्कन्धः। अतः चेत् गणितस्य ज्ञानं न वर्तते तर्हि कथं सिद्धान्तस्कन्धे गणितस्कन्धे वा गोले गतिः भविष्यति। अतः सिद्धान्तस्य वा गोलस्य अध्ययनात् पूर्वमेव गणितस्य अध्ययनं छात्रैः अवश्यमेव कर्तव्यम्। इत्यनेन प्रकारेण पाठस्यास्य परिपूर्तिः भवति। इत्युक्त्वा प्रणमामि विरमामि। जयतु संस्कृतं, जयतु भारतम्।